प्रियमित्राणि नमस्कारः। अष्टमकक्ष्यायाः रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं द्वितीयपाठस्य द्वितीयं भागं पठामः। पाठस्य नाम अस्ति बिलस्य वाणी न कदापि मे श्रुता इति। पाठस्य प्रथमे भागे अस्माभिः पठितं यत् एकः क्षुधार्तः सिंहः एकं बिलं दृष्ट्वा तस्मिन् बिले प्रविशति। यदा बिलस्य स्वामी दधिपुच्छः नाम शृगालः तत्र आगच्छति तदा सः सिंहस्य पदचिह्नानि दृष्ट्वा चिन्तयति यत् आत्मानं रक्षितुं किं करवाणि इति। तेन शृगालेन किं कृतम् इति अस्मिन् भागे पश्यामः। एवं विचिन्त्य दूरस्थः रवं कर्तुमारब्धः। भो बिल किं न स्मरसि यन्मया त्वया सह समयः कृतोऽस्ति यत् यदाहं बाह्यतः प्रत्यागमिष्यामि तदा त्वं माम् आकारयिष्यसि। एवं विचार्य सः शृगालः दूरे स्थित्वा एव आलापं कर्तुम् आरब्धवान्। रे विवर त्वं स्मरसि किं यत् अहं त्वया सह नियमं कृतवान् अस्मि यत् यदा अहं बहिस्तात् प्रति आगमिष्यामि तदा त्वं मम आवाहनं करिष्यसि इति अस्य वाक्यस्य भावार्थः। इदानीं शब्दार्थान् पश्यन्तु। विचिन्त्य अस्मिन् पदे वि उपसर्गात् चिन्तधातोः ल्यप् प्रत्ययः अस्ति। विचार्य इत्यर्थः। दूरस्थः इत्यत्र दूरस्थ इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् दूरे स्थितः इत्यर्थः। रवम् इत्यत्र रव इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं वर्तते, अर्थात् ध्वनिः अथवा शब्दः। कर्तुम् इति पदे क्री धातुः तुमुन् प्रत्ययः अस्ति। करणार्थम् अथवा करणाय इति अस्य अर्थः भवति। आरब्धः इति पदे आङ् इति उपसर्गपूर्वकात् रभ धातोः क्ता प्रत्ययः अस्ति। आरब्धवान् इत्यर्थः। स्मरसि अस्मिन् क्रियापदे स्मृ इति धातोः लट्लकारः मध्यमपुरुषः एकवचनम् अस्ति। स्मरणं करोषि इत्यर्थः। मया इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् शृगालेन। त्वया इत्यत्र युष्मद् इति दकारान्तसर्वनामशब्दः तृतीया विभक्तिः एकवचनम् अस्ति। अत्र सः इति योगात् त्वया इत्यत्र तृतीया विभक्तिः अस्ति। सः इति अव्ययपदम्, अर्थात् साकम् इति। समयः इत्यत्र समय इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् नियमः। कृतोऽस्ति इत्यत्र कृतः अस्ति इति विच्छेदः। कृतः इत्यत्र क्रि इति धातुः कृता प्रत्ययः। कृत इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। विहितः इत्यर्थः। अस्ति इत्यत्र अस् इति धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। वर्तते इत्यर्थः। यदाहम् अत्र यदा अहम् इति विच्छेदः। यदा इति अव्ययपदम् यस्मिन् समये इत्यर्थं बोधयति। अहम् इत्यत्र अस्मद्
इति सर्वनामशब्दः पुल्लिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् शृगालः बाह्यतः इति अव्ययपदं बहिस्तात् इत्यर्थं बोधयति। प्रत्यागमिष्यामि इति क्रियापदे प्रति आ उपसर्गौ गम धातुः लट्लकारः मध्यमपुरुषः एकवचनं च वर्तते, अर्थात् बिलं प्रति प्राप्स्यामि तदा इति अव्ययपदं तस्मिन् समये इत्यर्थं बोधयति। त्वम् इत्यत्र युष्मद् इति दकारान्तसर्वनामशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् गुहा। माम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् शृगालम्। आकारयिष्यसि इत्यत्र आङ् उपसर्गः क्रि इति धातुः णिच् प्रत्ययः लट्लकारः मध्यमपुरुषः एकवचनम् अस्ति। आवाहनं करिष्यसि इत्यर्थः। इदानीं प्रश्नोत्तराणां माध्यमेन भावं जानीमः। आरब्धः अर्थात् आरब्धवान्। कः आरब्धवान्? शृगालः आरब्धवान्। शृगालः किम् आरब्धवान्? शृगालः कर्तुम् आरब्धवान्। शृगालः किं कर्तुम् आरब्धवान्? शृगालः रवं कर्तुम् आरब्धवान्। कीदृशः शृगालः रवं कर्तुम् आरब्धवान्? दूरस्थः शृगालः रवं कर्तुम् आरब्धवान्। किं कृत्वा दूरस्थः शृगालः रवं कर्तुम् आरब्धवान्? विचिन्त्य दूरस्थः शृगालः रवं कर्तुम् आरब्धवान्। किं विचिन्त्य दूरस्थः शृगालः रवं कर्तुम् आरब्धवान्? आत्मरक्षणाय इदानीं किं करवाणि इति विचिन्त्य दूरस्थः शृगालः रवं कर्तुम् आरब्धवान्। स्मरसि अर्थात् स्मरणं करोषि। कः न स्मरति? बिलं न स्मरति। बिलं किं न स्मरति? बिलं समयं न स्मरति। समयः केन कृतः अस्ति? मया अर्थात् शृगालेन समयः कृतः अस्ति। शृगालेन केन सह समयः कृतः अस्ति? शृगालेन बिलेन सह समयः कृतः अस्ति। शृगालेन बिलेन सह कः समयः कृतः अस्ति? यदाहं बाह्यतः प्रत्यागमिष्यामि तदा त्वं माम् आकारयिष्यसि इति अयं समयः कृतः अस्ति। प्रत्यागमिष्यामि अर्थात् बिलं प्रति आगमिष्यामि। कः आगमिष्यति? अहम् अर्थात् शृगालः आगमिष्यति। शृगालः कुतः आगमिष्यति? शृगालः बाह्यतः आगमिष्यति। कः आकारयिष्यति? त्वम् अर्थात् बिलम् आकारयिष्यति। बिलं कम् आकारयिष्यति? बिलं माम् अर्थात् शृगालम् आकारयिष्यति। शृगालः पुनः अवदत्, यदि त्वं मां न आह्वयसि तर्हि अहं द्वितीयं बिलं यास्यामि इति। यदि त्वं मम आवाहनं न करिष्यसि तर्हि अहम् अन्यं बिलं गमिष्यामि इति भावार्थः। अधुना शब्दार्थान् पश्यामः। यदि इति विकल्पार्थबोधकम् अव्ययपदम्। त्वम् इत्यत्र युष्मद् इति दकारान्तसर्वनामशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् गुहा इति भावार्थः। माम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् शृगालम् आह्वयसि इति एतत् क्रियापदम्। अत्र आङ् उपसर्गः ह्वे
इति धातोः मध्यमपुरुषस्य एकवचनम् अस्ति। आवाहनं करोषि इत्यर्थः। तर्हि इति अव्ययपदं तस्मिन् समये इत्यर्थः। अहम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् शृगालः। द्वितीयं द्वितीय इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् अन्यम्। बिलम् इत्यत्र बिल इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च वर्तते, इत्युक्ते गुहाम्। यास्यामि इति एतत् क्रियापदम्। अत्र या धातुः लृट् लकारः उत्तमपुरुषः एकवचनम् अस्ति। गमिष्यामि इत्यर्थः। अधुना अस्य वाक्यस्य भावम् अवगच्छामः। आह्वयसि अर्थात् आवाहनं करोषि। कः न आह्वयति? गुहा न आह्वयति। गुहा कं न आह्वयति? गुहा माम् अर्थात् शृगालं न आह्वयति। कः यास्यति? शृगालः यास्यति। शृगालः कुत्र यास्यति? शृगालः द्वितीयं बिलं यास्यति। ततः सिंहः किम् अकरोत् इति अग्रे पश्यामः। अथ एतत् श्रुत्वा सिंहः अचिन्तयत्, नूनमेषा गुहा स्वामिनः सदा समाह्वानं करोति, परन्तु मद्भयात् न किञ्चित् वदति। शृगालस्य वचनम् आकर्ण्य सिंहः विचारम् अकरोत् यत् अवश्यम् एव एषा कन्दरा सर्वदा अस्य शृगालस्य अर्थात् स्वामिनः उचितम् आमन्त्रणं करोति, परन्तु अद्य मम भयकारणात् एषा न किमपि कथयति इति वाक्यस्य भावार्थः। अधुना शब्दार्थान् पश्यन्तु। अथ इति आरम्भसूचकम् अव्ययपदम्। अत्र वाक्यस्य आरम्भः अस्ति। एतत् श्रुत्वा इत्यत्र एतत् श्रुत्वा इति अस्य विच्छेदः। एतत् इत्यत्र एतद् इति दकारान्तसर्वनामशब्दः नपुंसकलिङ्गं द्वितीया विभक्तिः एकवचनम् अस्ति। इदम् इत्यर्थः। श्रुत्वा इति पदे श्रु धातोः त्वा प्रत्ययः वर्तते। श्रवणं कृत्वा इत्यर्थः। नूनमेषा इत्यत्र नूनम् एषा इति अस्य विभागः। नूनम् इति अव्ययपदम् अवश्यम् इत्यर्थं बोधयति। एषा इत्यत्र एतद् इति दकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् इयं। स्वामिनः इत्यत्र स्वामिन् इति नकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति, अर्थात् शृगालस्य। सदा इति अव्ययपदं सर्वदा इत्यर्थं बोधयति। समाह्वानम् इत्यत्र सम् उपसर्गः आह्वान इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं वर्तते, अर्थात् आकरणम् इत्यर्थः। परन्तु इति अव्ययपदं किन्तु इत्यर्थं बोधयति। मद्भयात् इत्यत्र मत् भयात् इति विच्छेदः, अर्थात् सिंहस्य भयकारणतः। मत् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति। भयात् इत्यत्र भय इति अकारान्तनपुंसकलिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति। वदति इत्यत्र
वद इति धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति इत्युक्ते कथयति। अधुना अस्य वाक्यस्य भावार्थं जानीमः। करोति अर्थात् कुर्वन् अस्ति। का करोति? गुहा करोति। गुहा किं करोति? गुहा समाह्वानं करोति। गुहा कस्य समाह्वानं करोति? गुहा स्वामिनः समाह्वानं करोति। गुहा स्वामिनः कदा समाह्वानं करोति? गुहा स्वामिनः सदा समाह्वानं करोति। का न वदति? गुहा न वदति। गुहा किं न वदति? गुहा किञ्चिद् अपि न वदति। गुहा कस्मात् न वदति? गुहा मम अर्थात् सिंहस्य भयात् न वदति। पुनः सः सिंहः कथयति। अथवा साध्विदम् उच्यते। भयसन्त्रस्तमनसां हस्तपादाधिकाः क्रियाः प्रवर्तन्ते न वाणी च वेपथुश्चाधिको भवेत्। आदौ श्लोकस्य पदच्छेदं कुर्मः। भय संत्रस्त मनसां हस्त पाद आदिकाः क्रियाः प्रवर्तन्ते न वाणी च वेपथुः च अधिकः भवेत्। इदानीम् अन्वयं पश्यन्तु। भयसंत्रस्तमनसां हस्तपादादिकाः क्रियाः वाणी च न प्रवर्तन्ते वेपथुः च अधिकः भवेत्। अधुना श्लोकस्य शब्दार्थान् अवगच्छामः। अथवा इति विकल्पार्थबोधकम् अव्ययपदम्। साध्विदम् इत्यत्र साधु इदम् इति विच्छेदः। अत्र इकारस्य स्थाने उकारः यणसन्धिः अस्ति। साधु इति अव्ययपदम् अस्ति, अर्थात् समीचीनम् इति। इदम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः नपुंसकलिङ्गम् प्रथमा विभक्तिः एकवचनम् अस्ति। एतत् इत्यर्थः। उच्यते इत्यत्र वच् धातोः कर्मणि लट्लकारे प्रथमपुरुषः एकवचनम् अस्ति इत्युक्ते कथ्यते। भयसंत्रस्तमनसाम् इत्यत्र भयसंत्रस्तमनस् इति सकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनं च वर्तते, अर्थात् भयकारणात् त्रस्तचेतसाम् अथवा जनानाम्। हस्तपादादिकाः अर्थात् पाणिपादादिकाः क्रियाः। क्रिया इति आकारान्त स्त्रीलिङ्गशब्दस्य प्रथमा विभक्तिः बहुवचनम्, अर्थात् कार्यकलापाः। वाणी इत्यत्र वाणी इति ईकारान्त स्त्रीलिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् ध्वनिः अथवा शब्दः। प्रवर्तन्ते इति एतत् क्रियापदं प्रा उपसर्गपूर्वकं वृत् धातोः प्रथमपुरुषस्य बहुवचनस्य रूपं वर्तते। निस्सरन्ति अस्य अर्थः भवति। वेपथुः इत्यत्र वेपथु इति ऊकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम्, अर्थात् कम्पनम्। अधिकः इत्यत्र अधिक इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम्, इत्युक्ते प्रचुरः भवेत् इति एतत् क्रियापदं भूधातोः विधिलिङ्लकारस्य प्रथमपुरुषस्य एकवचनस्य रूपं वर्तते। स्यात् इति अस्य अर्थः भवति। अधुना अस्य श्लोकस्य भावार्थं पश्यामः। भयकारणात् त्रस्तचेतसां जनानां पाणिपादादिकाः कार्यकलापाः न भवन्ति
अपि च मुखात् शब्दाः न निस्सरन्ति, एवञ्च तेषां कम्पनम् अपि अधिकं भवति। श्लोकस्य हिंदी भावं पश्यन्तु। डरे हुए लोगों के हाथ पैर और वाणी कार्य नहीं करते और शरीर डर के कारण बहुत अधिक कांपने लगता है। अधुना प्रश्नोत्तराणां माध्यमेन श्लोकस्य भावम् अवगच्छामः। प्रवर्तन्ते अर्थात् निस्सरन्ति। काः न प्रवर्तन्ते? हस्तपादादिकाः क्रियाः न प्रवर्तन्ते। पुनः का न प्रवर्तते? पुनः वाणी न प्रवर्तते। केषां हस्तपादादिकाः क्रियाः न प्रवर्तन्ते? भयसंत्रस्तमनसां हस्तपादादिकाः क्रियाः वाणी च न प्रवर्तन्ते। कः अधिकः भवेत्? वेपथुः अधिकः भवेत्। वेपथुः इत्यस्य कः अर्थः भवति? वेपथुः इत्यस्य अर्थः कम्पनम् इति भवति। एतत् विचिन्त्य सिंहः किं कृतवान् इति इदानीं पश्यामः। तदहम् अस्य आह्वानं करोमि। एवं सः बिले प्रविश्य मे भोज्यं भविष्यति। अस्य वाक्यस्य सरलार्थः, सम्प्रति अहम् एव शृगालम् आह्वयामि। अनेन प्रकारेण शृगालः बिले प्रवेशं करिष्यति, तदा अहं तं खादिष्यामि। इदानीं शब्दार्थान् पश्यामः। तदहम् इत्यत्र तत् अहम् इति विच्छेदः। तत् इति अव्ययपदम्। अहम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् सिंहः। अस्य इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः पुल्लिङ्गम् षष्ठी विभक्तिः एकवचनं वर्तते, अर्थात् शृगालस्य। आह्वानं करोमि अर्थात् आह्वयामि। आह्वानम् इत्यत्र आह्वान् इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं वर्तते। करोमि इत्यत्र क्रि इति धातुः लट् लकारः उत्तमपुरुषः एकवचनम् अस्ति। एवम् इति अव्ययपदम्। एवं प्रकारेण इत्यर्थं बोधयति। बिले इत्यत्र बिल इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, इत्युक्ते गुहायां। प्रविश्य इति पदे प्र उपसर्गपूर्वकात् विषधातोः ल्यप् प्रत्ययः वर्तते। प्रवेशं कृत्वा इति अस्य अर्थः भवति। मे इत्यत्र अस्मद् इति त्रिषु लिङ्गेषु समानस्य दकारान्तसर्वनामशब्दः षष्ठी विभक्तिः बहुवचनम्, अर्थात् मम अर्थात् सिंहस्य इति। भोज्यम् इत्यत्र भोज्य इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम्, अर्थात् भोजनम्। भविष्यति इति एतत् क्रियापदम्। अत्र भूधातोः लृट् लकारः प्रथमपुरुषः एकवचनम् अस्ति। अधुना प्रश्नोत्तराणां माध्यमेन अस्य वाक्यस्य भावं जानीमः। किं भविष्यति? भोज्यं भविष्यति। कस्य भोज्यं भविष्यति? मे अर्थात् सिंहस्य भोज्यं भविष्यति। कः सिंहस्य भोज्यं भविष्यति? सः अर्थात् शृगालः सिंहस्य भोज्यं भविष्यति। सः किं कृत्वा सिंहस्य भोज्यं भविष्यति? सः प्रविश्य सिंहस्य भोज्यं भविष्यति। सः कुत्र प्रविश्य सिंहस्य भोज्यं भविष्यति? सः बिले प्रविश्य सिंहस्य भोज्यं भविष्यति। शृगालः सिंहस्य भोज्यं भवेत्। एतदर्थं
सिंहः किं कर्तुं चिन्तयति? शृगालः सिंहस्य भोज्यं भवेत्। एतदर्थं सिंहः शृगालस्य आह्वानं कर्तुं चिन्तयति। इत्थं विचार्य सिंहः सहसा शृगालस्य आह्वानम् अकरोत्। एवं विचारं कृत्वा सिंहः अकस्मात् शृगालस्य आह्वानं कृतवान् इति भावः। शब्दार्थान् पश्यन्तु। इत्थम् इति अव्ययपदम् एवम् इत्यर्थं बोधयति। विचार्य इति अस्मिन् पदे वि उपसर्गः चर् धातुः णिच् ल्यप् प्रत्ययौ च स्तः विचारं कृत्वा इति अस्य अर्थः। सहसा अर्थात् अकस्मात्, अकरोत् इत्यत्र क्री इति धातुः लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् कृतवान्। अधुना प्रश्नोत्तराणां माध्यमेन वाक्यस्य भावम् अवगच्छामः। अकरोत् अर्थात् कृतवान्। कः अकरोत्? सिंहः अकरोत्। सिंहः किम् अकरोत्? सिंहः आह्वानम् अकरोत्। सिंहः कस्य आह्वानम् अकरोत्? सिंहः शृगालस्य आह्वानम् अकरोत्। सिंहः कथं शृगालस्य आह्वानम् अकरोत्? सिंहः सहसा शृगालस्य आह्वानम् अकरोत्। सिंहः किं विचार्य शृगालस्य आह्वानम् अकरोत्? मे भोज्यं भविष्यति इति विचार्य सिंहः शृगालस्य आह्वानम् अकरोत्। ततः किम् अभवत् इति अग्रे पश्यामः। सिंहस्य उच्चगर्जनप्रतिध्वनिना सा गुहा उच्चैः शृगालम् आह्वयत्। अस्य सरलार्थः सिंहस्य उच्चैः गर्जनस्य प्रतिशब्देन सा कन्दरा उच्चैः शृगालस्य आह्वानम् अकरोत्। वाक्यस्य शब्दार्थान् पश्यन्तु। उच्चगर्जनप्रतिध्वनिना अर्थात् उच्चैः गर्जनस्य प्रतिशब्देन, उच्चैः इति अव्ययपदम्, अर्थात् उच्चध्वनिना। आह्वयत् इति एतत् क्रियापदं वर्तते। अत्र आङ् उपसर्गः ह्वेय इति धातुः लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति। आह्वानम् अकरोत् इत्यर्थः। इदानीं भावम् अवगच्छामः। का आह्वयत्? सा गुहा आह्वयत्। सा गुहा कम् आह्वयत्? सा गुहा शृगालम् आह्वयत्। सा गुहा शृगालं कथम् आह्वयत्? सा गुहा उच्चैः शृगालम् आह्वयत्। सा गुहा केन उच्चैः शृगालम् आह्वयत्? सा गुहा उच्चगर्जनप्रतिध्वनिना उच्चैः शृगालम् आह्वयत्। कस्य उच्चगर्जनप्रतिध्वनिना सा गुहा उच्चैः शृगालम् आह्वयत्? सिंहस्य उच्चगर्जनप्रतिध्वनिना सा गुहा उच्चैः शृगालम् आह्वयत्। अनेन अन्येऽपि पशवः भयभीताः अभवन्। शृगालोऽपि ततः दूरं पलायमानः इमम् अपठत्। सिंहस्य गर्जनध्वनिना वनस्य अन्ये अपि पशवः भयात् भीताः जाताः। सः शृगालः अपि तस्मात् स्थानात् पलायनं कुर्वन् एतत् श्लोकम् उक्तवान् इति वाक्यस्य भावः। अधुना शब्दार्थान् अवगच्छामः। अनेन इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः नपुंसकलिङ्गं तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् गर्जनध्वनिना। अन्येऽपि इत्यत्र अन्ये अपि इति विच्छेदः। अन्ये इत्यत्र अन्य इति अकारान्तसर्वनामशब्दः पुल्लिङ्गे प्रथमा विभक्तिः बहुवचनम्। अपराः अपि इत्यर्थः। पशवः इत्यत्र पशु इति उकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः
बहुवचनम् अस्ति। इत्युक्ते जीवजन्तवः भयभीताः इति पदे भी इति धातोः भूतकालिककर्मणि क्तः प्रत्ययः अस्ति, अर्थात् भयाक्रान्ताः अभवन् इत्यत्र भू इति धातोः लङ्लकारे प्रथमपुरुषे बहुवचनम्, इत्युक्ते जाताः। पलायमानः इत्यत्र पलायमान इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। पलायनं कुर्वन् इत्यर्थः। इमम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः पुल्लिङ्गं द्वितीया विभक्तिः एकवचनं च वर्तते, अर्थात् एनं श्लोकम् इति भावार्थः। अपठत् इति एतत् क्रियापदम्। अत्र पठधातुः लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति। उक्तवान् इत्यर्थः। इदानीं भावावबोधनम्। अभवन् अर्थात् जाताः। के अभवन्? पशवः अभवन्। पशवः कीदृशाः अभवन्? पशवः भयभीताः अभवन्। पशवः केन भयभीताः अभवन्? पशवः सिंहस्य गर्जनध्वनिना भयभीताः अभवन्। अपठत् अर्थात् पठितवान्। कः अपठत्? शृगालः अपठत्। शृगालः किम् अपठत्? शृगालः इमं श्लोकम् अपठत्। कीदृशः शृगालः इमं श्लोकम् अपठत्? पलायमानः शृगालः इमं श्लोकम् अपठत्। कुत्र पलायमानः सः श्लोकम् अपठत्? दूरं पलायमानः सः श्लोकम् अपठत्। अनागतं यः कुरुते स शोभते, स शोच्यते यो न करोत्यनागतम्। वनेत्र संस्थस्य समागता जरा, बिलस्य वाणी न कदापि मे श्रुता। आदौ अस्य श्लोकस्य पदच्छेदं कुर्मः। अनागतं यः कुरुते सः शोभते सः शोच्यते यः न करोति अनागतं वने अत्र संस्थस्य समागता जरा बिलस्य वाणी न कदा अपि मे श्रुता। इदानीम् अन्वयं पश्यन्तु। यः अनागतं कुरुते सः शोभते, यः अनागतं न करोति सः शोच्यते। अत्र वने संस्थस्य जरा समागता, कदा अपि मे बिलस्य वाणी न श्रुता। अधुना श्लोकस्य शब्दार्थान् अवगच्छामः। अनागतं न आगतम् इति विग्रहः, अर्थात् आगम्यमानां विपत्तिम्। कुरुते इति एतत् क्रियापदं क्रीधातोः आत्मनेपदस्य लट्लकारस्य प्रथमपुरुषस्य एकवचनस्य रूपं वर्तते। करोति इत्यर्थः। शोभते इति एतत् क्रियापदं शुभ धातोः आत्मनेपदस्य लट्लकारस्य प्रथमपुरुषस्य एकवचनस्य रूपं वर्तते। शोभां प्राप्नोति इति अस्य अर्थः। शोच्यते इति एतत् क्रियापदं शुच धातोः आत्मनेपदस्य लट्लकारस्य प्रथमपुरुषस्य एकवचनस्य रूपं वर्तते। चिन्तनीयः भवति इति अस्य अर्थः। वनेत्र इत्यत्र वने अत्र इति विच्छेदः अस्मिन् वने इत्यर्थः। संस्थस्य अर्थात् वासं कुर्वतः। समागता इति पदे सम् आ उपसर्गपूर्वकात् गम धातोः कर्मणि भूतकालिकक्ता प्रत्ययः अस्ति। आगच्छत् इति अस्य अर्थः।
जरा इत्यत्र जरा इति आकारान्त स्त्रीलिङ्गशब्दस्य प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् वार्धक्यं वृद्धता इति। मे अर्थात् मया इति भावः। श्रुता इति भूतकालिककर्मणि कृता प्रत्ययः अस्ति, आकर्णिता इत्यर्थः। इदानीं प्रश्नोत्तराणां माध्यमेन भावम् अवगच्छामः। कुरुते अर्थात् करोति। किं करोति? अनागतम् अर्थात् विचार्य करोति। यः विचार्य कार्यं करोति सः कीदृशः भवति? यः विचार्य कार्यं करोति सः शोभायमानः भवति। यः अनागतम् अर्थात् विचार्य कार्यं न करोति सः कीदृशः भवति? यः अनागतम् अर्थात् विचार्य कार्यं न करोति सः दुःखितः भवति। समागता अर्थात् आगच्छत्। का समागता? जरा समागता। कस्य जरा समागता? शृगालस्य जरा समागता। कुत्र संस्थस्य शृगालस्य जरा समागता? वने संस्थस्य शृगालस्य जरा समागता। कस्मिन् वने संस्थस्य शृगालस्य जरा समागता? अत्र वने संस्थस्य शृगालस्य जरा समागता। श्रुता अर्थात् श्रवणं कृतं। का न श्रुता? वाणी न श्रुता। केन वाणी न श्रुता? मे अर्थात् शृगालेन वाणी न श्रुता। शृगालेन कस्य वाणी न श्रुता? शृगालेन बिलस्य वाणी न श्रुता। शृगालेन बिलस्य वाणी कदा न श्रुता? शृगालेन बिलस्य वाणी कदा अपि न श्रुता। इदानीं श्लोकस्य भावार्थम् अवगच्छामः। यः प्राणी आगम्यमानां विपत्तिं दूरं करोति सः शोभां प्राप्नोति। यः आगम्यमानां विपत्तिं दूरं न करोति सः प्राणी कष्टानि अनुभवति। अस्मिन् वने वासं कुर्वन् वार्धक्यम् आगतं, परन्तु मया गुहायाः ध्वनिः कदापि न श्रुता। रिटेक् श्रुतः। अद्य बिलात् शब्दः आयाति। अस्य अभिप्रायः वर्तते यत् अस्मिन् बिले निश्चयेन काचित् विपत्तिः तिष्ठति। अधुना हिंदी भावं पश्यन्तु। जो प्राणी आने वाली विपत्ति को दूर करने का उपाय करता है वही शोभायमान होता है। जो आने वाली विपत्ति को दूर करने का उपाय नहीं करता वह चिंतनीय होता है, अर्थात उसे कष्ट उठाने पड़ते हैं। इस वन में रहते हुए मुझे बुढ़ापा आ गया है, परंतु मैंने कभी भी गुफा की आवाज नहीं सुनी है। आज बिल से आवाज आ रही है, अतः यह किसी विपत्ति का संकेत है। मित्राणि, एतावता अस्माभिः द्वितीयपाठः पठितः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।